सर्वेभ्यो नमो नमः। इतः पूर्वं भवन्तः संस्कृतभाषायाः गद्यकाव्यपरम्परायाः परिचयः प्राप्तवन्तः। संस्कृतभाषायाः वाक्ये प्रयोगान् अपि जानन्ति। इदानीं गद्यपरम्परायाः प्रभागः निबन्धः इति विषये पठिष्यन्ति। निबन्धविषये ज्ञास्यन्ति। निबन्धस्य भाषां, शैलीं, प्रभागान् अपि पठिष्यन्ति। प्राचीनकालतः लेखनकला मानवजीवने विचार अभिव्यक्तये निश्चितदिशां ददाति। वाक्यरचना, अनुच्छेदरचना, निबन्धरचना, कथापत्रलेखन आदयश्च सन्ति। वाक्यरचनाकार्येषु आकाङ्क्षा, यत्र उद्देश्यविधेयश्च, कर्ता क्रिया च तेषां समञ्जनम्, अथ च योग्यता। वाक्येषु शब्दार्थनिबन्धः समुचितः स्यात्। तृतीयः आसक्तिः। कर्तुः क्रियायाश्च मध्ये निकटता एव। एतत् तत्त्वत्रय समन्वितो निबन्धः स्व अभिप्राय अभिव्यक्तये समर्थो भवति। गद्यं कवीनां निकषं वदन्ति इति भारतीयैः विद्वद्भिः गद्यकाव्यस्य महत्त्वं स्वीकृतम्। निबन्धरचना गद्यकाव्यस्य महत्त्वपूर्णम् अङ्गं वर्तते। विश्वस्य सर्वे मानवाः प्रकृतिप्रिया, विचारशीलाः, तर्कानुरागिणः तथा अन्वेषणतत्पराः भवन्ति। यदा क्रमिकरूपेण मर्यादिता भूत्वा लेखन्या सौष्ठवौदार्योपेत सुबोध सुललितभाषायाम् उपनिबद्धाः भवन्ति, तदा एव ते निबद्धाः कथ्यन्ते। निबन्धानां कृते तदुचिता शैली सामग्री चापेक्षते। एवं शैली सामग्री च त्रिभिः साधनैः सङ्कलिता भवति: प्रकृतिनिरीक्षणैः, अध्ययनैः, मननैश्च। एकस्मिन् निबन्धे प्रायः एकस्यैव विषयस्य सम्यग् वर्णनं क्रियते। तत्र एकस्यैव विषयस्य सम्यक् प्रतिपादनं च अपेक्ष्यते। निबन्धशैली मनोहारिणी भव्या, अर्थात् तत्र अङ्ग्रेजी, जर्मन्, फ्रेञ्च् भाषादिषु निबन्धविषये नव्या वैज्ञानिकी शैली समाश्रीयते। तत्र स्फुट अर्थता, मधुरता, स्निग्धता, स्वाभाविकता, असमासता, भाषायाः सौष्ठवं, परिमार्जनं, प्रयोगः, सुव्यवस्थितं, प्रामाणिकसामग्री सङ्कलितं। यदि निबन्धनिर्माणं स्यात् सैव वैज्ञानिकी शैली अस्ति। विषयावबोधः सारल्येन स्यात् इति यथाशक्ति प्रयतितम्। शास्त्रीयेषु विषयेषु शास्त्रीया शैली समाश्रिता। सामाजिका, राष्ट्रीया, आर्थिका, प्रकीर्णा, आधुनिकादिविषयका निबन्धाः युक्तिप्रमाणपुरस्सरं प्रामाणिकसामग्रीसङ्कलन समवेता उपन्यस्ताः। विषयविवेचने भारतीयानां पाश्चात्यानां च विपश्चितां तत्र तत्र किम् अभिप्रेतम् इत्यपि साधु उपन्यस्तम्। नैके सूक्तयः प्रमाणयन्ति यत् गद्यलेखकाः सर्वथा श्लाघ्याः भवन्ति। गद्यवाङ्मयस्य विभागेषु निबन्धरचना एकः विचारगम्भीरः विभागः। अत्र सर्वे सफलतां नाप्नुवन्ति। अतः निबन्धग्रन्थाः विरलाः दृश्यन्ते। सम्प्रति यः निबन्धशब्दः व्यवह्रियते सः आङ्ग्लभाषया एसे इत्यस्य भावं बोधयितुं क्रियते, यस्य अर्थः प्रयत्नः। किन्तु व्यवह्रियमाणः निबन्धशब्दः सम्प्रति उत्कृष्टबन्धं द्योतयति। इदानीं निबन्धस्य स्वरूपं। तत्र कोशे नि उपसर्गपूर्वक बन्धधातोः घञ् प्रत्यये नि उपसर्गात् बन्धधातोः निबन्धशब्दः निष्पद्यते, यस्य अर्थः भवति नियमेन बन्धः निबन्धः इति। निबन्धकारस्य आत्म अभिव्यक्तिः एव निबन्धस्य प्रमुखविशेषता वर्तते। निबन्धः विचाराणाम्, उदाहरणानां, कथायाश्च सम्मिश्रणं वर्तते।
निःशेषेण अखिलेन बध्यन्ते विचाराः अस्मिन् इति निबन्धः। एवं च प्रकर्षेण बध्यन्ते निबन्धाः अस्मिन् इति प्रबन्धः। वस्तुतः विद्वद्भिः निबन्ध इति शब्दस्य विश्लेषणम् अनुशीलनं विवेचनञ्च बहुधा प्रदर्शितम्। निबन्धस्य परिभाषापि बहुविधात्मिका दरीदृश्यते। आधुनिकनिबन्धविधायां यत्र वैयक्तिकविचाराणां स्वानुभूतीनाञ्च कलात्मकसूत्ररूपेण प्रयत्नपूर्वकं निबन्धनं प्राप्यते सैव निबन्धः इति लक्षणं वर्तते। अन्यपाश्चात्यविद्वान् कथयति यत् निबन्धलेखकस्य सामायिकचित्तवृत्तिं सातिशयचमत्कृतिरूपेण अभिव्यक्तीकरणमेव प्रस्तावो निबन्धो वा कथ्यते। हिन्दीभाषायां बाबू गुलाबराय इत्याख्येन निबन्धस्य लक्षणम् इत्थं प्रतिपादितं। निबन्धः सा गद्यमयी रचना कथ्यते यस्या सीमिताकारस्य मध्ये कस्यापि विषयस्य वर्णनं प्रतिपादनं वैयक्तिकरूपेण स्वच्छन्दत्वेन सौष्ठवेन सजीवत्वेन आवश्यकसङ्गत्या सम्बद्धतया च क्रियते। हिन्दीसाहित्ये गद्यविधासु निबन्धविधायाः महत्त्वपूर्णं स्थानं मन्यन्ते। आचार्य रामचन्द्रशुक्लमहोदयाः निबन्धविधां प्रौढप्रतिभायाः निदर्शनं स्वीकुर्वन्ति। तेषां कथनमस्ति यदि गद्यं कवीनां लेखकानां वा निकषं वर्तते तर्हि निबन्धो गद्यस्य निकषम् अस्ति। हिन्द्यां निबन्धशब्दस्य अर्थो निश्चितबन्ध इति मन्यते। तदनुसारं यत्र विचाराणां भावानां च गठनं सातिशयरूपेण वर्तते स एव बन्धो निबन्धः इति कथ्यते। वस्तुतः हिन्दीसाहित्ये प्रचलितोऽयं निबन्धशब्दः अङ्ग्रेजीभाषाया एसे इत्यस्य शब्दस्य अर्थे प्रयुक्तो भवति। एसे शब्दस्य अर्थो वर्तते प्रयत्नः, प्रयासो वा। मॉन्टेन्य नामकेन फ्रेञ्च लेखकेन सर्वप्रथमम् एसे शब्दस्य प्रयोगः कृतः, यस्य अर्थः टु अटेम्प्ट् अर्थात् प्रयासकरणं वर्तते। एसे अत्र एसेइस्ट् स्वव्यक्तित्वस्य अभिव्यक्तिकरणं वर्तते। एसे अत्र एसेइस्ट् स्वव्यक्तित्वस्य अभिव्यक्तिकरणं वर्तते। तन्मतानुसारं विविधविचाराणाम् उद्धरणानां कथानकानां च वैयक्तिकरूपेण प्रयत्नपूर्वकं मिश्रणम् एव निबन्धोऽस्ति। प्राचीनकालतः अद्यावधि निबन्धाय प्रचलितशब्दाः बहवः सन्ति। निबन्धरचनायाः ये शब्दाः व्यवहारे प्रचलिताः ते अत्र दृश्यन्ते। निबन्धः, अधिकरणं, प्रबन्धः, प्रस्तावः, सन्दर्भः, रचना इत्येते शब्दाः समानार्थकत्वेन व्यवह्रियन्ते। निबन्धः, निबन्धशब्दस्य अर्थो वर्तते तद्बन्धनं यस्मिन् विविधमतानां सङ्ग्रहो भवेत्। निबन्धशब्दः नि उपसर्गपूर्वकात् बधिबन्धने धातोः घञ् प्रत्यये कृते निष्पन्नो भवति। तस्मात् निबद्धनात् इति निबन्धः कथ्यते। हेमचन्द्राचार्यानुसारं निबन्धः ग्रन्थस्य वृत्तिः अस्ति। निबन्धस्य पर्यायः अधिकरणं। कौटिल्य अर्थशास्त्रे सुश्रुते चरके पूर्वोत्तरमीमांसयोश्च अधिकरणशब्दस्य प्रतिपादनं दृश्यते। अधिकरणशब्दः अधि उपसर्गपूर्वकात् डुक्रियकरणे धातोः अधिकरणे लुट् प्रत्यये कृते निष्पद्यते। हेमचन्द्र आचार्यानुसारम् एकन्यायोपपादनमधिकरणं कथ्यते। तेन अधिक्रियते यत्र विषयादि पञ्चावयव विवेचन उपेतग्रन्थः स अधिकरणसंज्ञको भवति। पूर्वमीमांसायाम् अधिकरणस्य लक्षणम् एवं विषयो विषयश्चैव पूर्वपक्षस्तथोत्तरं निर्णयश्चैति विसिद्धान्तः शास्त्र अधिकरणं स्मृतम्। एवं क्रमेण विवेचनम् अधिक्रियते इत्यधिकरणम्। पुरा
अधिकरणशब्दोऽयं शास्त्रीयविषयप्रतिपादनाय प्रयुक्तः अभवत्। तत्र प्रबन्धः। निबन्धरचनायाः कृते प्रचलित अन्यः शब्दः प्रबन्धः इत्यपि प्रसिद्धोऽस्ति। प्रबध्यते इति प्रबन्धः। प्र उपसर्गात् बन्धधातोः घञ् प्रत्यये कृते सन्दर्भार्थे प्रबन्धशब्दः त्रिकाण्डशेषे प्रपठ्यते। प्र उपसर्गपूर्वात् बन्धधातोः घञ् प्रत्यये भावे कृते निष्पन्नोऽयं प्रबन्धशब्दः काव्यादिग्रन्थाय प्रयुज्यते। न्यायशास्त्रे प्रबन्धरचनाया अपि विषयादीनि पञ्चाङ्गानि स्वीक्रियन्ते। निबन्धरचनायाः कृते प्रस्तावशब्दस्यापि प्रयोगो भवति। प्र उपसर्गपूर्वात् स्तु धातोः प्रे दुस्तुस्त्रुवः इति पाणिनीयसूत्रात् घञ् प्रत्यये कृते प्रस्ताव इति शब्दो निष्पन्नो भवति। अमरकोशानुसारं प्रस्तावशब्दस्य अर्थो अवसरः, प्रसङ्गः इति भानुदीक्षितस्य कथनं वर्तते। काव्यप्रकाशे प्रस्तावशब्दः प्रकरणार्थे प्रयुक्तोऽस्ति। यथा प्रस्तावदेशकालादेर्वैशिष्ट्यात् प्रतिभाजुषाम् इत्यस्य वृत्तिभागे प्रस्तावः प्रकरणम् इति कथितं वर्तते। रचना। रचनायाः शाब्दिकार्थः व्यवस्थापनं सज्जीकरणं च वर्तते। आङ्ग्लभाषायां कम्पोजिशन् कथ्यते। रचना इत्यस्य शब्दस्य व्युत्पत्तिः रमधातोः युच् प्रत्ययेन सञ्जाता। भाषाक्षेत्रेषु रचनायाः तात्पर्यं विचाराणां भावानां च मौखिकी लेखिकी वा क्रमबद्धा अभिव्यक्तिः वर्तते। रचना लेखनकौशलेन सम्बद्धा भवति। लेखनकौशलस्य महत्त्वपूर्णसोपानं रचनाकार्येण सम्पन्नं भवति। इदानीं निबन्धस्य प्रभागाः। यथा मानवशरीरस्य अङ्गानि भवन्ति तथैव निबन्धरूपिशाः शरीरस्यापि अङ्गानि भवन्ति। निबन्धस्तु अङ्गीपदार्थाः तस्य अवयवाः एवं भवन्ति। निबन्धस्य आरम्भः। भूमिका प्रस्तावना इति रूपं। शीर्षकस्य स्पष्टीकरणम्, अर्थः, स्वरूपं, परिभाषा अर्थात् प्रस्तूयन्ते विचाराः अस्मिन् इति प्रस्तावः। प्रस्तावितविषयस्य वर्णनम् एव प्रस्तावो अभिधीयते। निबन्धस्य मध्यभागः। तत्र प्रसारः। एषः प्रमुखः भागः वर्तते। विषयवस्तुना विस्तृतपरिचयः महत्त्वपूर्णो भागः। पक्षविपक्षयोः विचाराणां विषयवस्तूनां च प्रतिपादनं वर्तते। द्वितीयः भागः व्याख्या। विषयविश्लेषणं च। विषयवस्तूनां विस्तृतवर्णनं स्वकथनसमर्थनाय सूक्तीनां, पद्यानां, श्लोकानाम् उद्धरणम् अपि कर्तुम् उचितम्। शब्दानां वाक्यानां च प्रयोगे सावधानता आवश्यकी। एवं कृते सति निबन्धस्य कलेवरः सुललितो भविष्यति। तथा कथनस्य वाक्यस्य वचसश्च पुष्टिः अपि भविष्यति। निबन्धस्य तृतीयो प्रभागः उपसंहारः। निबन्धस्य सारांशोऽपि वर्तते। निबन्धस्य महत्त्वपूर्णसारः। निबन्धस्य अन्तः संक्षिप्तः, स्वाभाविकः, प्रभावशाली च भवेत्। यथा अवतरणिका सूक्ष्मा तथैव उपसंहारोऽपि नातिदीर्घः युज्यते। उपसंहारोऽपि रुचिकरः स्यात्। इदानीं निबन्धस्य भाषा। निबन्धे भाषा सरला, सुबोध्या, परिष्कृता, हृदयग्राहिणी इति च भवेत्। यद्यपि सन्धिः शब्दसाधनाय सङ्कल्प्यते तथापि सविवक्षाम् अपेक्षते इति नियमांशम् आश्रित्य यत्र यत्र क्लिष्टता अनुभूता तत्र तत्र सन्धिनियमशैथिल्यम् आचरितम्। एतादृशी एव स्थितिः समासप्रयोगस्यापि वर्तते। भाषा नातिकठिना, नातिसरला, नातिपाण्डित्यप्रदर्शनपरा, न दुरवबोधा, न दुर्ग्राह्या, न भावबोधनसामर्थ्यरहिता, न निस्सारा, न च
पादपूर्त्येकदृशा प्रयुक्ता। परिष्कृत्या सममेव अर्थगाम्भीर्यं रुचिरपदावलीसङ्कलनं माधुर्यं प्राञ्जलत्वं च संगृहीतं स्यात्। परिष्कृत्या सममेव अर्थगाम्भीर्यं रुचिरपदावलीसङ्कलनं माधुर्यं प्राञ्जलत्वं च संगृहीतं स्यात् इति प्रतिपदं प्रायत्यत्। ते विद्वद्भिर्लोकधर्मयोगधर्मे क्षान्वीक्ष्य न विप्रतिपत्तव्याः। भाषाविषये इदं चापरं वक्तव्यं यत् क्वचित् क्वचित् अर्थस्पष्टीकरणम् आश्रित्य सति सम्भवेऽपि समाश्रयणे न अनिवार्यतः सन्धिप्रयोगो विहितः। यत्र कृतेऽपि सन्धौ नार्थावगमे काठिन्यं तत्र सन्धिर्विहितः। अर्थावबोधे काठिन्ये सति सन्धिपरिहारो विहितः। निबन्धस्य भाषायां नवीनेषु निबन्धग्रन्थेषु विविधविषयावगाहि ज्ञानं सङ्गृह्येत। गीर्वाणवाण्यास्तत्र तथाविधं स्वरूपम् उपस्थाप्येत यथा देववाण्यां विदुषाम् अभिरुचिर्वर्धेत। तादृशी भाषा प्रयुज्येत या सारल्येन हृदयङ्गमा स्यात्। विषयविवेचनं तथा प्रस्तुयेत यथा ज्ञानसंवर्धनेन सममेव प्रामाणिकी सामग्री अपि समुपस्थापयेत्। तत्र पाण्डित्यप्रदर्शनं निरस्य दार्शनिकीं भाषाशैलीम् अननुरुध्य अनर्थकं वाग्जालं परिहाराय अनपेक्षितम् अपास्य परिष्कृतया भाषया प्राञ्जलया शैल्या हृदयङ्गमया भाव अभिव्यक्तिप्रक्रियया मनोज्ञया साधिष्ठया प्रेष्ठया विवृत्या विषयप्रतिपादनं स्यात्। इदानीं निबन्धस्य प्रतिपाद्याः विषयाः तस्य प्रकाराः निबन्धग्रन्थाश्च विव्रियते। निबन्धेषु प्रतिपाद्यविषयाणाम् आनन्त्यं निबन्धकर्तृवृद्धिवैचित्र्यविभेदत्वं च दृश्यते। एतेन कति प्रकारकाः निबन्धाः इति पृथक्तया निर्देष्टुं न शक्यते। भाव विषय विचारानुसारेण निबन्धाः त्रिधा पञ्चधा च भवन्ति। गुणदोषविवेचनात्मकभेदेन निबन्धस्य पञ्चप्रभागाः स्वीक्रियन्ते। अतः स्वाभिप्रायस्य निबन्धनम् एव निबन्धः। इदानीं निबन्धस्य प्रतिपाद्या विषयाः तेषां प्रकाराः निबन्धग्रन्थश्च विव्रियते। वर्णनात्मके परवादिकं स्थानं व्यक्तिविशेषः ऋतुः इत्यादयः। विवरणात्मके अर्थव्यवस्था अन्तराष्ट्रीयसम्बन्धिविषयाः इत्यादयः भवेयुः। विचारात्मकविषयवस्तुके पक्ष विपक्ष नकारात्मक सकारात्मक लाभो हानिः इत्याह समीक्षात्मकनिबन्धाः वर्णितुं शक्यन्ते। आख्यानात्मके सूक्तिः कथनं विचारादिविषयवस्तूनां निबन्धः। कल्पनात्मके निबन्धे ललितनिबन्धवर्णनात्मकं विश्लेषणात्मकं विचारात्मकं एवं भावनात्मकनिबन्धलेखनभाषाशैली वाक्यरचना अलङ्कारान् भाणकादिसंयोजनं भवति। प्राचीनसंस्कृतवाङ्मये धर्मशास्त्रसिद्धान्तानां विवेचनाय निबन्धग्रन्थाः विरच्यन्ते स्म। तत्र आदौ लेखकः पूर्वपक्षस्य कृते बहूनि प्रमाणानि उपस्थापयति, यानि तदभीष्टं सिद्धान्तानां प्रतिकृतानि सन्ति। ततः पूर्वपक्षस्य सर्वासां शङ्कानां समुचितानि उत्तराणि प्रदाय समाधानं क्रियते। समस्यानाम् अन्ते सिद्धान्तानां परिपुष्टये अपराण्यपि कानिचित् प्रमाणानि उपस्थाप्यन्ते, यतः यत्र प्रमाणानां निबन्धनं क्रियते ततः इमे निबन्धग्रन्थाः इति उच्यन्ते। आधुनिकनिबन्धशब्दः तामेव भावधाराम् उररीकृत्य प्रवर्तते इति
केषाञ्चिन्मतम्। निबन्धानां विषय अवबोधने प्राचीना नवीना आधुनिका निबन्धाः निदर्शनभूताः सन्ति। संस्कृते प्रचलिता वैदिकशास्त्रीया निबन्धाः, साहित्यिका निबन्धाः, काव्यशास्त्रीया निबन्धाः, भाषावैज्ञानिका निबन्धाः, दार्शनिका निबन्धाः, सांस्कृतिका निबन्धाः, राष्ट्रीया निबन्धाः, सामाजिका निबन्धाः, आर्थिका निबन्धाः, शैक्षिका निबन्धाः, प्रकीर्णा निबन्धाः, आधुनिका निबन्धाः इत्यादयः सन्ति। निबन्धविधायाः निःसीमक्षेत्रवशात् यद्यपि तेषां चतुर्भेदत्वं नास्ति सर्वसम्मतं, यतो यस्य विश्लेषणात्मक, विवादात्मक, आलोचनात्मक, आख्यानात्मकश्च अन्येपि भेदोपभेदाः कर्तुं शक्यन्ते। परं तात्विकदृष्ट्या भेदानाम् येषाम् उक्तभेदेष्वेव समावेशः क्रियते। एवं च एते निबन्धाः आदर्शमूलकाः, वर्णनामूलकाः, मनोरञ्जनात्मकाः, शिक्षामूलकाः, जीवनवृत्तात्मकाः, देशात्मबोधकाश्च सन्ति। सामान्येन निबन्धस्य चत्वारः प्रकाराः स्वीक्रियन्ते: वर्णनात्मकः, विवरणात्मकः, विचारात्मकः, भावात्मकश्चेति। उक्तभेदेषु वर्णनात्मकनिबन्धस्य सम्बन्धः अधिकत्वेन कालेन सह, विचारात्मकनिबन्धस्य तर्केण साकं, विवरणात्मकनिबन्धस्य कालेन सार्धं, भावात्मकनिबन्धस्य हृदयेन सह भवति। यद्यपि काव्यस्य एतानि कल्पना, राग, बुद्धि, शैली इत्यादीनि तत्त्वानि सर्वेषु निबन्धभेदेषु अनिवार्यरूपेण वर्तन्ते, तथापि विवरणात्मकनिबन्धेषु बुद्धितत्त्वस्य, भावात्मकनिबन्धेषु च रागतत्त्वस्य प्राधान्यं दृश्यते। शैलीतत्त्वं तु चतुर्भेदेषु समानरूपेण विद्यते। इदानीम् एतेषां निबन्धानां पृथक् पृथक् विवेचनं विधीयते। तत्र प्रथमः वर्णनात्मकनिबन्धः। वर्णनात्मकनिबन्धेषु चेतनम् अचेतनं वा प्राकृतिकं, भौगोलिकं, भौतिकम् अथवा कश्चित् पदार्थम् अधिकृत्य तत्स्वरूपसङ्कल्पनानिरूपणं विचार्यते। यथा भौगोलिकस्थितेः दर्शनीयस्थानानां, वनपर्वत पर्यावरण जलवायुप्रकृतीनां, पर्वोत्सव सम्मेलनानां च वर्णनम् अस्मिन् प्रभागे भवति। अस्य सम्बन्धः प्रायशो देशविशेषेण सह भवति। एषु निबन्धेषु निबन्धलेखकः वर्ण्यविषये वैयक्तिक अनुभवानां, स्वविचाराणां च समावेशः कुरुते। निबन्धेऽस्मिन् व्यासशैल्यां सरससरलसुबोधशब्दानां प्रयोगो वर्तते। वर्ण्यविषयस्य विशदविश्लेषणं, तुलनात्मकवर्णनं वा एवं विधेषु सजीवता समावेशाय, चित्ताकर्षणाय च क्रियते। एवं वर्णनात्मकनिबन्धः निबन्धलेखनेषु प्राधान्येन दृष्टिगोचरो दृश्यते। द्वितीयः प्रभागे विवरणात्मकनिबन्धः। ऐतिहासिको, सामायिकी वा घटनां, साहसपूर्णकार्यं, युद्धयात्रा, मृगयाम्, आविष्कारान्, जीवनवृत्तान्तान् वा निविष्ट्य तद् आख्यानपराः निबन्धाः विवरणात्मकाः कथ्यन्ते। विवरणात्मकनिबन्धानां सम्बन्धः प्रायशः कालेन सह भवति। एतेषु च कथात्मकतायाः प्राधान्यं वर्तते। एवं विधेषु निबन्धेषु व्यासशैल्यां सरसतायै, सुबोधतायै, रोचकतायै च स्वकल्पनाशक्तेः अनुभूतेश्च बाहुल्यं प्राप्नुते। विवरणात्मकनिबन्धेषु वर्णनशीलतायाः प्राचुर्यं, वर्ण्यविषयाणां च घटनात्मकत्वं वर्तते। तत्र तृतीयः प्रभागे विचारात्मकनिबन्धः। एषु प्रभागेषु निबन्धेषु लेखकस्य बौद्धिकविवेचनस्य प्राधान्यं दृश्यते। मनोवैज्ञानिकं, दार्शनिकम्, आध्यात्मिकं वा शास्त्रीयविषयम् अवधार्य
आलोचनात्मक विश्लेषणात्मक तुलनात्मक दृष्ट्या सपक्ष विपक्ष निर्देश पुरस्सरं तद् गुणदोषादि विवेचनपराः निबन्धाः विचारात्मकाः विवेचनात्मकाः गवेषणात्मकाः आलोचनात्मकाः वा लिख्यन्ते। तर्कोपन्यासः सप्रमाणप्रस्तुतिकरणं तस्य खण्डनं मण्डनं विश्लेषणं च विचारात्मकनिबन्धानां मुख्य आकर्षणः दृश्यते। आचार्य रामचन्द्र शुक्लस्य कथनम् अस्ति यत् शुद्धविचारात्मकनिबन्धानाम् उत्कर्षः तत्रैव कथयितुं शक्यते यत्र एकैकस्मिन् अनुच्छेदेन सविचाराः सातिशयरूपेण समाविष्टा स्युः। ये च विचाराः कस्यापि सम्बन्धस्य विचारखण्डस्य कृते भवेयुः। एवं विधेषु निबन्धेषु भाषाशैलीतत्त्वानां गृह्णता सामासिकता शब्दबाहुल्यं च वर्तते। यद्यपि व्यासशैल्याः चूणिकायाः प्रयोगः अधिकतरो विधीयते। भावात्मकनिबन्धेषु वैचारिकतत्त्वस्य मनोभावात्मकतायाः वा प्राधान्यं दृश्यते। तत्र बुद्धितत्त्वस्य न्यूनता च वर्तते। येषु निबन्धेषु भावात्मकतयाः वस्तुतः काव्यरूपा शैल्या स्वानुभवश्च विवरणं दरीदृश्यते। भावात्मकनिबन्धस्य लेखनं सर्वेषां कृते सहजं सुकरं नास्ति। यतो हि येषु निबन्धेषु भावनानां प्राधान्यं वर्तते तेषां वर्णनेषु विस्तृत गभीर अनुभूतेः सूक्ष्मभावनायाश्च अपेक्षा भवितव्या। यत्र निबन्धकर्तुः स्ववैचारिकप्रतिबिम्बः सरसरसविधानं भावव्यञ्जना चात्र विशिष्टरूपेण दरीदृश्यते। वस्तुतः भावात्मकनिबन्धेष्वपि लेखकस्य बुद्धिनिरूपणं वर्तते। तथापि प्राधान्येन स्वभावानाम् अनुभवानां च विवेचनं संयोजनं च प्राप्नुते। येषु निबन्धेषु धाराशैल्याः तरङ्गशैल्याः विक्षेपशैल्याः प्रयोगाः व्यवह्रियन्ते। धाराशैल्यां भावधारा प्रवाहमयी भवन्ति समानदशायां प्रवहति, किन्तु तरङ्गशैल्या भावाः तरङ्गेव भासन्ते। विक्षेपशैल्यां भावधारा प्रकीर्तिता प्रस्खलन्तीव दृश्यते। तत्र तारतम्यस्य अभावो वर्तते। वस्तुतः अधुना विद्वद्भिः निबन्धानां प्रायशः त्रीन् प्रकारान् स्वीक्रियन्ते, यथा वर्णनात्मका, विवरणात्मका, विचारात्मकाश्च। निबन्धानां विषयसङ्ग्रहे काचिद् नवीनता अत्र परिलक्षिष्यते। संस्कृते प्रचलिताः शास्त्रीयाः साहित्यिकाः प्रकीर्णाश्च विषयाः समेषामेव दृग्गोचरताम् उपयान्ति। परम् अद्यत्वे न प्राचीना एव विषयाः पर्याप्ताः। आधुनिका अपि विषयाः सर्वत्र जिज्ञासाविषयाः परीक्षाविषयाश्च वर्तन्ते। तद्यथा पञ्चवर्षीया योजना, कुटीरोद्योगः, सहकारितान्दोलनं, परिवारनियोजनं, जनतन्त्रं, समाजवादः, साम्यवादः, विश्वशान्तेः उपायः, छात्राणां राजनीतौ प्रवेशः, भारतीयानां भाषाविज्ञाने योगदानं, भाषोत्पत्तिविषयका वादाः, विज्ञानस्य लाभाः दोषाश्च, भारतीयशिक्षापद्धतौ अपेक्षिता परिष्काराः, अभिनवभारते संस्कृतम्, अनुशासनसमस्या, त्रिभाषासूत्रं संस्कृतं च इत्यादयः। एवमेतद् ज्ञायते यद् यथैव शास्त्रीयाणां विषयाणां महत्त्वं वर्तन्ते तथैव प्रचलितानामपि विषयाणां गौरवास्पदत्वं वर्तन्ते। इदानीं निबन्धस्य शैलीं वर्ण्यते। शीलमेव स्वार्थे शै प्रत्यये गीषि यलोपः शैली इति पदं सिद्ध्यति। निबन्धे परिमार्जितभाषाभावयोः समन्वितैव शैली भवेत्। निबन्धाः सर्वाधुनिकविषय
वस्तुसमन्वलिताः युगोपयोगिनः शिक्षणीयाश्च भवेयुः। निबन्धेषु शैली अभिनवा, भाषा सरला मंजुला सुबोध्या च भवेत्। विशेषतः सार्वभौम प्रसंगाधारिताः निबन्धाः नूतनयुगस्थ युवसमाज मनोविज्ञानाश्रिताः विलसन्ति। निबन्धस्य शैली विक्षेपः वर्णनात्मकः, विचारात्मकः, भावात्मकः, आलोचनात्मकः, बोधगम्यः, स्वच्छः एवं च प्रभावयुक्तो भवेत्। वस्तुतः निबन्धशैली द्विविधा। प्रसादगुणयुक्ता, तत्र असाधारणरूपेण सहज सरल सुबोध बोधगम्य भाषायां भावव्यक्तिकरणमेव प्रसादशैली उच्यते। अपरा च समासशैली। असमानभाषायाः भावव्यक्तीकरणं समासशैली उच्यते। निबन्धस्य शैली मनोहारिणी भव्या, अर्थात तत्र स्फुट अर्थता, मधुरता, स्निग्धता, स्वाभाविकता, असमासता, भाषायाः सौष्ठवं, परिमार्जनम्, आर्द्रवं, संदिग्ध प्रचलित शब्दालङ्काराणां प्रयोगः, पुनरुक्तता अभावश्च आवश्यकः। हृदयेन हृदयस्य आत्मीयतास्थापनमेव निबन्धस्य लक्ष्यम्। तत्र पाण्डित्यप्रदर्शनं विदस्य अनुपयोगिविवरणं निरस्य वाग्जालं परिहृत्य साधिष्ठया विवृत्या विषयप्रतिपादनं व्यधायि। भाषा सुरुचिरा, प्रौढा, परिष्कृता, मनोज्ञा स्याद् इति प्रतिपदं प्रयत्न आस्थितः। शास्त्रीयेषु विषयेषु शास्त्रीया शैली समाश्रिता। विषय प्रतिपादनं शास्त्रीयया पद्धत्या व्यधायि। विषयावबोधः सारल्येन स्याद् इति यथाशक्ति प्रयतितव्यम्। सामाजिका, राष्ट्रीया, आर्थिकादिविषयका निबन्धाः युक्तिप्रमाणपुरस्सरं प्रामाणिकसामग्रीसङ्कलनं समवेत्य उपन्यसनीयम्। निबन्धेषु शैली तेषां विवरणलेखनं कथं भूयात् ते अत्र समासत उपस्थाप्यन्ते। शास्त्रीयाणां, वैज्ञानिकानां, लौकिकानां च विषयाणां संग्रहः। सरस, सरल, ललित, परिष्कृत, प्राञ्जलभाषाप्रयोगः। वर्णनसौन्दर्यं, स्फुटाभावाभिव्यक्तिः, व्याकरण त्रुट्यभावश्च। शास्त्रीयविषयैः सहैव राष्ट्रीय, सांस्कृतिक, सामाजिक, आर्थिक, शैक्षिकादि विषयाणां विवेचनं विश्लेषणं च। विषयप्रतिपादने वैज्ञानिक्या नवीनतमशैल्याः समाश्रयणं। तत्तद्विषयविवेचने प्रामाणिकसामग्रीसङ्कलनं, प्रामाणिकः सन्दर्भनिर्देशश्च। विविधस्तरीयनिबन्धानां प्रामाणिकः विश्लेषणं। राष्ट्रीय, सामाजिक, आर्थिकादिविषयविवेचने प्रामाणिकसामग्रीसङ्कलनं। तद्विषये भारतीय पाश्चात्यादिविदुषां मतप्रकाशनम्। सामान्यतः गद्यविधायां लेखनं वैदिककालत एव वरीवर्ति। संस्कृतनाटकेष्वपि गद्यलेखनं संवादभाषाप्रवाहणत्वेन स्वतन्त्रविधारूपेण वा दर्शनं समजायत। नाटकेषु संवादरूपे परिचयात्मकवर्णने गद्यस्य प्रयोगो वर्तते। कादम्बरी, दशकुमारचरितं, चारुदत्तं, पंचतन्त्रं, हितोपदेशः इत्यादयः बहवः गद्यकाव्येषु लब्धप्रतिष्ठाः ग्रन्थाः सन्ति। आयुर्वेदैः ज्योतिषशास्त्रे, नीतिशास्त्रे, साहित्यशास्त्रे एवं अन्येषु वाङ्मयेषु च सर्वत्रैव गद्यविधायां लेखनं दरीदृश्यते। साहित्ये काव्यं, नाटकं, कथात्मकं गद्यसाहित्यं, काव्यात्मकं गद्यसाहित्यं, निबन्धसाहित्यं, साहित्यलोचनादिकं चेत्याद्याः अनेकाः विधाः वर्गीक्रियन्ते समीक्षकैः। एतासु विधासु गद्यसाहित्ये यत्र कथात्मकस्य गद्यस्य, काव्यात्मकस्य वा गद्यस्य वैशिष्ट्यमुपलभ्यते तत्रैव निबन्धस्यापि महत्त्वपूर्णं स्थानं वरीवर्ति इत्यत्र नास्ति कापि संशीतिः। अग्रिमे पाठे
वर्णनात्मकनिबन्धविषये पर्यावरणनिबन्धविषयः भवान् पठिष्यन्ति। धन्यवादः।